ईपीजी पाठशालायां भवतां सर्वेषां स्वागतं वर्तते। मम नाम जवाहरलालः। अहं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य सर्वदर्शन विभागे सहायक आचार्यपदे नियुक्तोऽस्मि। अद्य वयम् अस्मिन् पाठे मीमांसा दर्शन साहित्यस्य उद्भवः विकासश्च इति विषयम् अधिकृत्य पठिष्यामः। तत्र आदौ प्रस्तावना प्रस्तूयते। भारतीय दर्शनेषु मीमांसा दर्शनस्य स्थानं महत्वपूर्णं वर्तते। विषयबाहुल्यदृष्ट्या विषयगाम्भीर्यदृष्ट्या च अस्य दर्शनस्य प्रशस्तिः नितरां विद्यते। वैदिककर्मकाण्डरूपेण वाक्यशास्त्ररूपेण च नैकासां समस्यानां समाधानाय इदं शास्त्रं न केवलं दर्शनसाहित्याय अपि तु व्याकरणधर्मशास्त्रादीनाम् अध्ययनाय च अत्यन्तमेव उपादेयं वर्तते। कुमारेल वचनानुरोधेन मीमांसाख्या तु विधेयं बहुविद्यान्तराश्रिता इति। विचारप्रधानस्य अस्य शास्त्रस्य विचारशास्त्रम् इत्यभिधानं सर्वत्रैव शास्त्रे कृतं वर्तते। विचारोपायभूतं न्यायनिबन्धनं मीमांसाशास्त्रम्। पदवाक्यप्रमाणशास्त्रेषु च इदं शास्त्रं वाक्यशास्त्ररूपेणापि विदुषां शोभते। यतो हि वाक्यनिर्णयाय यावन्ति साधनानि इदं शास्त्रं प्रस्तुवति नान्यन्यत् शास्त्रम्। शास्त्रे प्रकरणादिभिः वाक्यार्थानां नियमनम् अश्च उपक्रमोपसंहारादिभिः लिङ्गैः ज्ञानस्य अनिवार्यतां साधितं वर्तते। अतएव इदं शास्त्रं वाक्यशास्त्ररूपेण अत्यन्तमेव महत्वपूर्णं वर्तते। अस्य शास्त्रस्य मुख्यः प्रतिपाद्य विषयः वर्तते धर्मविचारः। विधिविहितत्वात् धर्मस्य मूलं वेद एव। तत्र विधि मंत्र नामधेय अर्थवाद निषेध भेदेन वेदः चतुर्विधः। तेषु विधेः प्राधान्यात् विधिपदेन वेद एव ग्राह्यः। तथा ही चोदनालक्षणो अर्थो धर्मः इति जैमिनिना प्रोक्तम्। अतः अस्मिन् पाठे मीमांसा दर्शन साहित्यस्य उद्भवः विकासश्च शास्त्रकर्तॄणाम् आचार्याणां कालक्रमेण विचार्यते। मीमांसा सूत्राणां रचयिता महर्षि जैमिनिः वर्तते। मीमांसा दर्शनस्य मूलग्रन्थः वर्तते जैमिनिसूत्रम्। मीमांसा सूत्रं वा। तत्र सूत्राणां संख्या वर्तते 45,700 मीमांसा सूत्रं 12 अध्यायेषु विभक्तं वर्तते। अतएवेदं मीमांसा सूत्रं 12 अध्यायी 12 लक्षणी नाम्नापि ज्ञायते। महर्षि जैमिनिः देवताकाण्डाख्यो अन्येषां चतुर्णाम् अध्यायानामपि रचनाम् अकरोत्। येषु सूत्राणां संख्या वर्तते 37,400। एवं महर्षि जैमिनिः 16 अध्यायानां रचनां विधाय इमां दर्शनं पूरितवान्। मीमांसा नाम पूजित विचारः। विचारो नाम मननम्। मनन मानवः मननशील प्राणिरस्ति। विचारहीनः मानवः पशुतुल्यः भवति। विचारस्य उत्कर्षेण मानवस्य मानवतायाश्च उत्कर्षः संभवति। अयमेव विचारः परिपक्वताम् आपनोति तदा आचाररूपेण परिणमति। यो विचारः आचारो वा भारतीयमनीषिभिः कर्तव्यः धर्मः उक्तः। अयमेव विचाराख्यः धर्मः मीमांसापदवाच्यः। अर्थात् पूजित विचारो नाम धर्म इति फलति। स एव मीमांसायाः प्रतिपाद्य विषयः। आचार्य शंकरस्य शब्देषु पूजितानां विचाराणां राशिरितीयं विचारसरणी मीमांसा इति। पूजित विचार वचनो मीमांसा शब्दः। एतदेव विचार प्रमुखमधिकृत्य विचारशास्त्रस्य प्रवृत्तेः मीमांसायाः उदयस्य चेतिवृत्तं जैमिनि महर्षेः प्राप्यते। मीमांसायाः विचारात्मकत्वे कस्यापि संदेहो नास्ति। अतएव इदं विचारशास्त्रम् इति कथनं न युक्तिविहीनम्। आचार्य माधवेन जैमिनि न्यायमालायाः जिज्ञासाधिकरणे शास्त्रमिदम् अभिलक्ष्य विचारशास्त्र शब्दः प्रयुक्तः। स्वाध्यायो अध्येतव्यः इत्यस्य विधानस्य प्रयुक्तितः आचारशास्त्रं नारभ्यम आरभ्यम
वेति संशयः। वेदे अनेकेषु स्थलेषु उक्त विचाराः प्रवर्तिताः सन्ति। पार्थ सारथि मिश्रेण स्वकीये श्लोकवार्तिक व्याख्याने मीमांसायाः अनादितां साधयता एवं उद्धृता। ब्रह्मा प्रजापतये मीमांसां प्रोवाच सोऽपि इंद्राय सोऽप्यादित्याय सच वसिष्ठाय सोऽपि पराशराय पराशरः कृष्णद्वैपायनाय सोऽपि जैमिनये सचा सोपदेशानन्तरम् इमं न्यायं ग्रंथे निबद्धवान् इति। महर्षि जैमिनेः प्रामाणिकम् इति वृत्तं यद्यपि नोपलभ्यते, प्राचीन साहित्ये नैक प्रकरणेन जैमिनि निर्दिष्टो वर्तते। क्वचित् मीमांसा गृह्य सूत्रयोः कर्तृत्वेन सामवेद प्रवर्तकत्वेन च निर्दिष्टः, क्वचित् ज्योतिर्वित्वेन उल्लिखितो वर्तते, क्वचित् योगाचार्य रूपेण, क्वचित् ब्रह्म विद्या विशेषज्ञ रूपेण पुराण काव्यादि प्राचीन साहित्यातिरिक्तेषु मीमांसा सूत्रेषु अपि जैमिनेः अभिधानम् अनेकेषु स्थलेषु वर्तते। तथा ही कर्मण्यपि जैमिनिः फलार्थत्वात् अधिकं च विवरणं जैमिनिः स्तोभ शब्दत्वात् जैमिनेः परतन्त्रत्वापत्तेः स्वतंत्र प्रतिषेधः स्यात् इत्यादि। तेषु अस्य विचारशास्त्रस्य मीमांसाशास्त्रस्य मीमांसासूत्रकर्तुः प्रवर्तकस्य वा महर्षि जैमिनेः केवलं विष्णुशर्मणः पंचतंत्रे हस्तिना सम्मर्दनस्य सूचना अवश्यं लभते। जैमिनेः समयः ख्रीष्टीय द्वितीय शताब्दीतः पूर्वं भवितुं नार्हति, यतो हि सवादरायणस्य समकालिकः आसीत्। नागार्जुनेन प्रवर्तितं शून्यवादं स वेत्ति स्म इति प्रोफेसर याकोबी महोदयः प्रतिपादयति। महामहोपाध्यायः उमेशमिश्रः जैमिनेः समयः ख्रीष्टात् 102 वर्षाणि पूर्वं निर्धारयति। तैरुक्तं यत् जैमिनीयसूत्राणां प्रथमो व्याख्याता उपवर्षो बभूव। समालोचकाः उपवर्षस्य कालं पतञ्जलेः पूर्वं साधयन्ति। एवं पतञ्जलेः कालात् पूर्वम् उपवर्षस्य तस्मात् पूर्वं जैमिनेः कालः इति विचारः युक्तियुक्तः भाति। महामहोपाध्यायः पट्टाभिराम शास्त्री वर्यैः इतोपि पूर्वं निर्धारितः। भर्तृमित्रः रत्नाकरे श्लोकवार्तिकस्य 10वें श्लोके भर्तृमित्रस्य भाष्यस्य वर्णनं प्राप्यते, परन्तु तद्भाष्यम् अनुपलब्धं वर्तते। भर्तृमित्रः तत्त्वशुद्धिनाम्न्याः वृत्तेः रचनां कृतवान्। तत्र चार्वाकसिद्धान्तस्य समर्थनं वर्तते। मीमांसा हि भर्तृमित्रादिभिः आलोकयतीव लोकायति कृता, परन्तु भर्तृमित्रेण तस्य निराकरणं कृतं। प्रायेणैव हि मीमांसा लोके लोकायति कृता, तामास्तिक प्रथे कर्तुं यत्नः कृतो मया। जैमिनीय सूत्रोपरि आचार्योपवर्षस्य बोधायनस्य भवदासस्य च वृत्तिरपि आसीदिति आचार्याणाम् अभिमतं। तथा ही सबरस्वामी भगवान उपवर्षः अथवा वृत्तिकारः। एवं च कुमारिलभट्टः श्लोकवार्तिके वदति वृत्त्यन्तरेषु केषुचित्। आचार्यमिश्राः वृत्त्यन्तरेषु केषुचित् इति पदेन भवदासादीन् गृह्णन्ति। वदति च भट्टपादः प्रदर्शनार्थमित्येके केचिन्नानार्थवाचिनः समुदायादवच्छिन्नं भवदासेन कल्पितात्। अयं च सुदीर्घकालः मीमांसादर्शनस्य आदिमः कालः इति वक्तुं शक्यते। सबरस्वामिनः पूर्वं मीमांसाशास्त्रस्य स्थितिः अनिश्चितायाम् अवस्थायाम् अभवत्। केवलं याज्ञिकपरम्पराणां समीकरणे एव तस्याः शक्तिः निहिता आसन्। आचार्यसबरस्य उदयं यावत् ईदृशाः अपि सम्प्रदायाः समुदिताः आसन् ये वेदान् आक्षिपन्ति स्म। यदर्थं सबरस्वामिने कटिबद्धता आवश्यकी अभूत्। आत्मतत्व विवेचनावसरे विज्ञानवादस्य खण्डनम् अस्य प्रत्यक्षं प्रमाणं वर्तते। अत्रैव मीमांसाशास्त्रं यत्पूर्वं केवलं याज्ञिक विचारधारायाः एकं शास्त्रम् आसीत्,
वेदस्य रक्षाव्रतं धारयति। यस्य निर्वाहाय अस्य दर्शनस्य समग्र विशेषतानां निधित्वेन कर्तव्यता समापन्ना इदं युगं तासामेव विशिष्टावश्यकतानां पूर्तेः संकलितं स्वरूपं विद्यते। सबरस्वामिनो जीवन विषये निश्चित तथ्यानि न प्राप्तः। कतिपयानां विद्वांसां मन्तव्यमस्ति यत् सबरस्वामिनः देशकाल विषये अस्ति विद्वत्सु विप्रतिपत्तिः। सबरस्वामिनः एक एव रचना मीमांसा सूत्रोपरि साबरभाष्यं विद्यते, या च तेषां ख्यातये तां च सरस्वत्या वरदपुत्र साधनाय पर्याप्ता विद्यते। मीमांसायाः क्षेत्रे जैमिनी सूत्रानन्तरं सर्वतः प्रथमा कृति अयमेव उपलभ्यते। अतएव अस्य प्राचीनत्वं सुस्पष्टमेव। संस्कृत साहित्ये विभिन्न विषयेषु भाष्याणि प्रणीतानि सन्ति। तेभ्यः सर्वेभ्यः इयं रचना आधारभूमिः पथप्रदर्शको च वर्तते। आचार्य शङ्करस्त्वेतेषां शैल्याः अनुकरणं बहुत्र भाष्ये कृतवान्। तथा ही सबरस्वामी कथयति, धर्मः प्रसिद्धो अप्रसिद्धो वा प्रसिद्धश्चेन्न जिज्ञासितव्यः अप्रसिद्धश्चेन्नेतराम्। शांकर भाष्येऽपि ब्रह्म प्रसिद्धम अप्रसिद्धम वा प्रसिद्धम चेन न जिज्ञासितव्यम अप्रसिद्धम चेन नेतराम। सबरस्वामिनः इमां विस्तृतां कृतिं वयं 12 संकलन रूपेण प्राप्नुमः, यस्यां शतशः पादाः सहस्रोऽधिकरणानि च वर्तन्ते। साबरभाष्यस्य व्याख्याकारेषु कुमारिलभट्टः प्रभाकरमिश्राश्च प्रमुखाः सन्ति। अनयोः द्वयोः नाम्ना मीमांसादर्शनस्य भाट्टमतं गुरुमतं च इति द्वौ सम्प्रदायौ प्रवर्तितौ। मुरारी नाम्ना तृतीयो व्याख्यारोपि अभूत्, परन्तु तस्य व्याख्याग्रन्थः नोपलभ्यते। तेषु प्रथमः आचार्यः कुमारिलः वर्तते। सबरस्वामी यां धारां प्रवाहयत् तस्य विकासे कुमारिलभट्टस्य अद्वितीयं स्थानं वर्तते। कुमारिलभट्टस्य प्राक् मीमांसादर्शनस्य स्थितिः अत्यन्तमेव दयनीया आसीत्। बौद्ध सिद्धान्तस्य प्रभावेण हिंदू संस्कृतिः अथ च वैदिकं दर्शनं क्षीणतां याति स्म। अस्मिन् संकटापन्ने काले वैदिक दर्शनस्य उत वा मीमांसादर्शनस्य संरक्षणाय कुमारिलभट्ट सदृशानां विद्वांसाम् आविर्भावः जातः। एतेषां कालः अनेकेषां प्रमाणानां समर्थनेन 700 ईस्वी निर्धारयितुं शक्यते। एते शंकराचार्यस्य समकालिका आसन्निति शंकरदिग्विजये अस्ति उल्लेखः। कुमारिलभट्ट शंकराचार्ययोः शास्त्रार्थं दार्शनिकजगति प्रसिद्धमस्ति। कुमारिलभट्टः मीमांसायाः कर्मसिद्धान्तस्य प्रतिपादकः, आचार्य शंकरश्च ज्ञानसिद्धान्तस्य समर्थकः। एवं श्रूयते यत् यदा आचार्य कुमारिलभट्टः शास्त्रार्थे शंकराचार्येण पराजितो जातः तदा वेदांत सिद्धान्तस्य अनुगामी अभवत्। मीमांसादर्शने साबरभाष्योपरि आचार्य कुमारिलस्य त्रयः महत्वपूर्णः टीकाग्रन्थाः प्रसिद्धाः सन्ति। साबरभाष्यं त्रेधा विभज्य ते व्याख्यामकुर्वन्। तेषु प्रथमः श्लोकवार्तिकाख्यः। अयं व्याख्याग्रन्थः साबरभाष्यस्य तर्कपादोपरि वर्तते। द्वितीयः व्याख्याग्रन्थः वर्तते तन्त्रवार्तिकाख्यः। अयं व्याख्याग्रन्थः प्रथमाध्यायस्य द्वितीयपादादारभ्य तृतीयाध्यायं यावत् वर्तते। तृतीयः व्याख्याग्रन्थः टुप् टीका नाम्ना विख्यातः वर्तते। अयं व्याख्याग्रन्थः साबरभाष्यस्य अन्तिमेषु 9 अध्यायेषु वर्तते। अस्याः टुप् टीकायाः उपरि वेङ्कटदीक्षितस्य वार्तिकाभरण नाम्नी टीका वर्तते। एताभ्यः तिसृभ्यो रचनाभ्यो अतिरिक्तं बृहत् टीका अथवा मध्यम टीकायाश्च कर्तृरूपेणापि आचार्य कुमारिलं स्वीकुर्वन्ति। श्लोकवार्तिकस्य अर्थोपपत्ति परिच्छेदे
एवं उल्लेखः उपलभ्यते। तत्र श्लोकवार्तिकस्य त्रयः टीकाग्रन्थाः उम्बेकभट्टस्य तात्पर्यटीका स्फोटवादान्ता, पार्थसारथिमिश्रस्य न्यायरत्नाकरः सम्पूर्णः, सुचरितमिश्रस्य काशिका स्फोटवादान्ता। श्लोकवार्तिकस्य आङ्ग्लभाषायाम् अनुवादो गङ्गानाथ झा महोदयैः कृतः। तन्त्रवार्तिकस्य 6 व्याख्याग्रन्थाः सन्ति। तेषु सोमेश्वरकृतन्यायसुधा, कमलाकरभट्टस्य भावार्थः, गोपालभट्टस्य मिताक्षरा, परितोषमिश्रस्य अजिता, अन्नमभट्टस्य सुबोधिनी, गंगाधरमिश्रस्य न्यायपरायणः इति। एवमेव टुप्टीकायाः अपि 3 व्याख्याग्रन्थाः वर्तन्ते। पार्थसारथिमिश्रस्य तन्त्ररत्नं, वेङ्कटेशस्य वार्तिकाभरणम्, उत्तमश्लोकतीर्थस्य लघुन्यायसुधा इति। एतासु सर्वासु रचनासु कुमारिलस्य स्वाभाविकः प्रवाहः दृश्यते। वैदिकविषयाणां लौकिकरूपप्रदानं भट्टस्य एकं प्रमुखं वैशिष्ट्यं वर्तते। कुमारिलभट्टस्य अनुयायिषु मण्डनमिश्रस्य एकम् ऐतिहासिकं स्थानम् अस्ति। मण्डनमिश्रस्य जीवनकालसन्दर्भे भगवत्पादैः सह यः शास्त्रार्थः सञ्जातः स एव निर्णायकत्वेन स्वीकर्तव्यो भवति। शास्त्रचर्चायाः परिणामः परस्पर गुरुशिष्य भाव स्वीकार एव पर्यवस्यति। शास्त्रस्य निर्णायिका मण्डनमिश्रस्य धर्मपत्नी भगवती भारत्येव आसीत्। शास्त्रार्थे पराजयानन्तरं मण्डनमिश्रः शङ्कराचार्यस्य शिष्यत्वम् अङ्गीकृत्य मीमांसकोऽपि सन् परिनिष्ठितो वेदान्तविज्ञः अभूत्। ज्ञानवाप्तिदृष्ट्या मण्डनमिश्रः कुमारिलभट्टपादानां शिष्यः आसन्। कुमारिलभट्टस्य शिष्योऽपि सन् मण्डनमिश्रः विधिविवेके तत्र तत्र भट्टपादमतं समालोचयन् प्रतिभाति। तथापि अलं वा गुरुभिर्विवादेन इत्यादि वाक्येन ज्ञायते यत् मण्डनमिश्रः कुमारिलभट्टे पूज्यत्व बुद्धिमादधति इति। मण्डनमिश्र प्रणीतेषु ग्रन्थेषु अप्रतिहत वैदुष्यं प्रस्फुरति। तेषु मीमांसायां विधिविवेकः, विभ्रमविवेकः, भावनाविवेकः, मीमांसानुक्रमणिका चेति प्रसिद्धाः सन्ति। वेदान्ते स्फोटसिद्धिः, ब्रह्मसिद्धिः, नैष्कर्म्यसिद्धिः, तैत्तिरीय बृहदारण्यकोपनिषद भाष्यवार्तिकम् इत्येवम् आदयो ग्रन्थाः प्रसिद्धाः सन्ति। इमे भट्टमतप्रकाशकाः प्राचीनाः ग्रन्थाः सन्ति। यद्यपि मण्डनमिश्रः कुमारिलभट्टस्य शिष्यः वर्तते, तथापि विधिविवेके स्वकीयं स्वतन्त्रं मतम् उपस्थापयति। सर्वतन्त्र स्वतंत्र वाचस्पति मिश्रकृत न्यायकणिका व्याख्यया सह विधिविवेकः प्रकाशितः वर्तते। विभ्रम विवेके ख्यातीनां विचारः वर्तते। भावना विवेके प्राधान्येन भावनायाः एव विचारः वर्तते। तत्र मंगलपद्ये लिखति तेषां पुरतो भावनास्वरूपं स्पष्टतया प्रकटयितुम् इच्छामि। संसर्गमोहेन मोहिताः भ्रान्ताः वर्तते। तथा ही संसर्गमोहित धियो विविक्तं धातुगोचरात् भावात्मानं न पश्यन्ति ये तेभ्यः स विविच्यते। मीमांसानुक्रमणिका कश्चन प्रकरण ग्रन्थः वर्तते यश्च मण्डनमिश्रस्य वैदुष्यं द्योतयति। अत्र मण्डनमिश्रस्य इदं वैशिष्ट्यं यत् एकैकेन पादेन तत्तदधिकरणसिद्धान्तः प्रदर्शितः। एवं क्रमेण आचार्य मण्डनमिश्रः मीमांसादर्शने उन्नतशिखरं प्राप्तं। ब्रह्मसिद्धिः, नैष्कर्म्यसिद्धिः ग्रन्थप्रणयनावसरे अयं सुरेश्वाचार्य नाम्ना वेदान्ती जातः। वाचस्पतिमिश्रः अयमाचार्यः मीमांसा संप्रदाये वरिष्ठः सन् अपि क्वचित् वेदान्ते, क्वचित् सांख्ययोगयोः, क्वचित् न्याये स्वकीयं वैशिष्ट्यं स्थापयति। अतएव अस्य आचार्यस्य प्रसिद्धिः सर्वतंत्र स्वतंत्र रूपेण सर्वेषु तंत्रेषु अस्य स्वतंत्रा गतिः। वेदान्ते स्वपत्न्याः चिरस्मरणाय भामती नाम्ना शाङ्करभाष्यस्य व्याख्यां
रचितवान्। तत्र भामत्यां स्वयमेव लिखति यन्न्यायकणिका तत्त्वसमीक्षा तत्त्वबिन्दुभिः यन्न्यायसाङ्ख्ययोगानां वेदान्तानां निबन्धनैः। तत्र न्यायकणिका मण्डनमिश्रकृत विविधविवेकस्य व्याख्यारूपा वैदुष्यप्रकर्षिका वर्तते। वाचस्पतिमिश्रेण प्रायशः व्याख्यात्मकाः एव ग्रन्थाः प्रणीताः। पार्थसारथिमिश्रः मीमांसादर्शनस्य इतिहासे पार्थसारथिमिश्रस्य स्थानमपि अत्युन्नतं वर्तते। विशेषतः भाट्टपरम्परायाः प्रतिष्ठा सम्पादने पार्थसारथिमिश्रस्य अवदानम् अविस्मरणीयं विद्यते। यद्यपि पार्थसारथेः पूर्वं मण्डनमिश्र वाचस्पतिमिश्र प्रभृतयः उद्भटाः विद्वांसः मीमांसकाः अभूवन्, तथापि पार्थसारथेः आगमनं तु नूतनम् एव महत्त्वं भजते। यतो हि एते आचार्याः भट्टपादानां यावन्तः सिद्धान्ताः तेषां संरक्षणं संवर्धनं च वैदुष्येण वहन्ति स्म। अस्मिन् कर्मणि पार्थसारथिमिश्रः सफलतामवाप्य नूतनमीमांसाधारायाः प्रवर्तकोऽपि अभवत्। सूत्रभाष्यवार्तिकारूढान् विषयान् संकल्य स्वतन्त्राधिकरणरूपेण प्रवर्तनाख्यं यत् कार्यं तद् अस्यैवेति वर्तते। मीमांसादर्शने पार्थसारथिमिश्रस्य चत्वारो ग्रन्थाः प्रसिद्धाः सन्ति। द्वौ ग्रन्थौ भट्टपादव्याख्यारूपौ, द्वौ मौलिकौ च। न्यायरत्नाकरः तन्त्ररत्नं च श्लोकवार्तिकस्य टुप्टीकयोः व्याख्यारूपौ। न्यायरत्नमाला शास्त्रदीपिका चेति स्वतन्त्रौ ग्रन्थौ वर्तेते। न्यायरत्नमाला पार्थसारथेः प्रथमः ग्रन्थः वर्तते। अस्मिन् ग्रन्थे भट्टप्रभाकरयोः विवादास्पदानां विषयाणां प्राधान्येन निरूपणं वर्तते। सुचरितमिश्रः कुमारिलभट्टस्य अनुयायिषु सुचरितमिश्रः काशिकानामकस्य ग्रन्थस्य प्रणयनं कृतवान्। काशिका श्लोकवार्तिकस्य टीका वर्तते। सोमेश्वरभट्टः कुमारिलभट्टस्य तन्त्रवार्तिके न्यायसुधा नामकस्य टीकाग्रन्थस्य प्रणयनं कृतवान्। अस्य न्यायसुधाग्रन्थस्य अपरं नाम राणक अपि वर्तते। रामकृष्णभट्टः पार्थसारथिमिश्रकृत शास्त्रदीपिकायाः तर्कपादोपरि युक्तस्नेहपूर्णी सिद्धान्तचन्द्रिका नाम्नी बृहत् टीका प्रणीता अनेन रामकृष्णभट्टेन। सोमनाथः शास्त्रदीपिकोपरि मयूखमल्लिका प्रणीतवान्। माधवाचार्यः न्यायमालाविस्तारनामकः प्रकरणग्रन्थः प्रणीतः अनेनाचार्येण। वेदान्तदेशिकः माधवसमकालीने वेदान्तदेशिकेन तर्कपादस्य मीमांसापादुका नामकः पद्यात्मकटीकाग्रन्थः प्रणीतः। शेश्वरमीमांसायाः प्रणेता अपि अयमेव आचार्यः वर्तते। कृष्णयज्वा मीमांसादर्शनस्य मौलिकसिद्धान्तानां परिज्ञानाय मीमांसादर्शनस्य प्रकरणग्रन्थः वर्तते। मीमांसापरिभाषा अस्य प्रकरणग्रन्थस्य मीमांसापरिभाषाग्रन्थस्य कर्ता अस्ति श्रीमद्कृष्णयज्वा। शङ्करभट्टः आचार्य शङ्करभट्टेन सुबोधिनी मीमांसा बलप्रकाशनामकः ग्रन्थः प्रणीतः। आपदेवः आपदेवकृत मीमांसा न्यायप्रकाशः मीमांसादर्शनस्य अतीव महत्वपूर्णः ग्रन्थः वर्तते। खण्डदेवः मीमांसादर्शनस्य भट्टमतस्य नवीनमतस्य उद्भावकः आचार्यः वर्तते। अस्य त्रयः प्रमुखाः ग्रन्थाः सन्ति: भाट्टकौस्तुभं, भाट्टदीपिका, भाट्टरहस्यं च। भाट्टदीपिकोपरि त्रयः टीकाग्रन्थाः उपलभ्यन्ते: शम्भुभट्टकृत प्रभावशाली, भास्कररायकृत भाट्टचन्द्रिका, वाञ्छेश्वरयज्वाकृत भाट्टचिन्तामणिः। अप्पयदीक्षितः आचार्य अप्पयदीक्षितस्य मीमांसादर्शनस्य चत्वारः प्रमुखाः ग्रन्थाः सन्ति: विधिरसायनम्, उपक्रमपराक्रमः, वादनक्षत्रावलिः, चित्रकूटः। ततश्च आचार्य लौङ्गाक्षी भास्करस्य अर्थसंग्रहः मीमांसादर्शनस्य अत्यन्तमेव महत्वपूर्णः ग्रन्थः वर्तते।
आचार्यो अन्नम भट्टकृत तंत्रवार्तिकस्य सुबोधिनी टीका आचार्य रामेश्वर सूरिणः द्वादशलक्षण्याः सुबोधिनी टीका इत्यादयः मीमांसा दर्शनस्य महत्वपूर्णाः ग्रन्थाः सन्ति। प्रभाकर मिश्रः कुमारिल भट्टानन्तरं मीमांसा दर्शनस्य प्रभावी आचार्यः वर्तते आचार्य प्रभाकरः। मीमांसा दर्शने आचार्य प्रभाकर परंपरा इति नाम्ना स्वतंत्रः संप्रदायः प्राचलत्। दार्शनिक दृष्ट्या शास्त्रीय आधारेण च संपन्नत्वाद् इयं परंपरा भारतीय वाङ्मये प्राप्तोच्चैस्तमा स्थाना वर्तते। आचार्य कुमारिलवत् आचार्य प्रभाकरोपि सबर स्वामी भाष्यस्य व्याख्यां कृतवान्। आचार्य प्रभाकर मिश्रः साबर भाष्योपरि बृहति नाम्नी टीकां प्रणीतवान्। अस्याः बृहति टीकायाः अपरं नाम निबन्धनोऽपि वर्तते। अतएव आचार्य प्रभाकर मिश्रः निबन्धकारः। सबर भाष्योपरि लघ्वी नाम्नी टीकायाः उल्लेखोऽपि विद्यते। आचार्य प्रभाकरस्य यस्य अपरं नाम विवरणं वर्तते। प्रभाकर मिश्र मत प्रतिष्ठापकाचार्यः आचार्य शालिखनाथ मिश्रः बृहतेः उपरि ऋजु विमला पंचिका लघ्वेः उपरि दीपशिखा पंचिका टीका कृता। अथ च प्रकरण पंचिका नामकस्य प्रकरण ग्रन्थस्य प्रणयनमपि कृतं। भवनाथः शालिकनाथानन्तरं नैविवेकस्य प्रणेता आचार्यः भवनाथः एव प्रभाकर परंपरायाः अधिकृतः विद्वान् स्वीक्रियते। नैविवेकः जैमिनी सूत्राणां व्याख्यात्मकः वर्तते। मीमांसा दर्शनस्यात्र अधिकरणानां व्याख्यानं वर्तते। नैविवेकः अत्यन्तमेव प्रौढग्रन्थः वर्तते। अस्य ग्रन्थस्योपरि आचार्य रन्तिदेवस्य विवेकतत्त्वनाम्नी टीका, आचार्य वरदराजस्य नैविवेकदीपिका, आचार्य शङ्करमिश्रस्य पंजिका टीका, आचार्य दामोदरस्य अलङ्कारनाम्नी टीका च वर्तते। प्रभाकर संप्रदायस्य आचार्येषु प्रभाकर विजयस्य कर्तुः, नन्दीश्वरस्य तन्त्ररहस्यस्य कर्तुः आचार्य रामानुजस्य उल्लेखोऽपि वर्तते। मुरारी मिश्रः भट्ट प्रभाकर संप्रदायातिरिक्तो यः संप्रदायः मीमांसा दर्शने प्रचलितः वर्तते तस्य प्रवर्तकः वर्तते आचार्य मुरारी मिश्रः। अतएव अयं संप्रदायः मुरारी मत नाम्ना मीमांसा जगति प्रसिद्धः वर्तते। मुरारेस्तृतीयः पन्था इति प्रसिद्धमाभणकं वर्तते। आसु तिसृषु परंपरासु भाट्ट परंपरायाः सर्वाधिक प्रचारो अभूत्। प्रभाकर परंपरायाः ततो अल्पयान् प्रचारो जातः। इयं तृतीया मुरारी परंपरा तु नाम मात्रावशिष्टैव, यतो हि एतत् अस्या परंपरा लिखितस्य साहित्यस्य प्रायो लोपः वर्तते। तथापि एतस्याः परंपरायाः शास्त्रीयं स्वरूपं तु यत्र तत्र अस्माभिः प्राप्यते एव। इदानीं विषय संग्रहः प्रस्तूयते। भारतीय दर्शनेषु विविध शास्त्रत्वेन मीमांसा दर्शनस्य स्थानम् अत्यन्तमेव महत्वपूर्णं प्रसिद्धं च वर्तते। अस्मिन् पाठे अस्माभिः मीमांसा दर्शनस्य उद्भवः कथं जातः, कथं च अस्य दर्शन साहित्यस्य विकासः अभवत् इत्यादीनां विषयाणां सविस्तरेण अध्ययनं कृतं। ततः परं मीमांसा दर्शनस्य कथं विविध संप्रदाय भेदेन भाटमतस्य, गुरुमतस्य, मुरारीमतस्य च विकासः अभवत् तेषां साहित्यानां च संक्षेपेण उपस्थापनेन अस्मिन् पाठे मया विचारः कृतः। मन्ये यत् अनेन पाठेन मीमांसा दर्शन साहित्यस्य सामान्य परिचयः भवतः कृते लाभकरः भवेत् इति। शुभं भवतु। धन्यवादः। नमस्कारः।